नारायण कवचम। सच्चिदानंद रूपाय विश्वोत्पत्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयम् नुमः। सच्चिदानंद रूपाय विश्वोत्पत्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयम् नुमः। सच्चिदानंद रूपाय विश्वोत्पत्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयम् नुमः। राजोवाच यया गुप्त सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा अतथायिनः शत्रुन् येन गुप्तो अजयन् मृदे। श्रीशुक उवाच मृदः पुरोहितस्त्वाष्ट्रः महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैकमनाशृणु। विश्वरूप उवाच दौदाङ्ग्रिपाणिराचम्य सपवित्र उदङ्मुखः कृदस्वाङ्गकरन्यासः मन्त्राभ्यां वाग्यदशुजिः नारायणमयं वर्म संनहेद्वय आगते पादयोर्जानुनोरुर्वो उदरे हृद्यतोरसि मुखे शिरस्यानुपूर्व्याद् ओंकारादीनि विन्यसेद् ओं नमो नारायणायेदि विपर्ययमथापि वां करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्दम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये नगारं शिखया दिशेद् वेकारं नेत्रयोर्युज्यात् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तद् सर्वदिक्षु विनिर्दिशेद् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तभो मूर्तिम् इमं मन्त्रमुदाहरेद्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मपदगेन्द्रपृष्ठे दरारि चर्मासि गदेषु चाप पाशान्तदानो अष्टगुणोऽष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशाद् स्थलेषु माया वडुवामनो व्यात् त्रिविक्रमख्ये वधु विश्वरूपः दुर्गेष्वडव्याजिमुखादिषु प्रभुः पाया नृसिंहो असुरयूधपारिः विमुञ्चतो यस्य महाटहासं दिशो विनेदुर्न्यपदं शगर्भाः रक्षत्वसौ मा ध्वनियज्ञकल्पः स्वदंष्टयोनी ददरो वराः रामोद्रिकूडेष्वदविप्रवासे स लक्ष्मणो व्याद्भरदाग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादाद् नारायणपादुनरश्च हासाद् दत्तस्त्वयोगा ददयोगनादः पायाद्गुणेश कपिलकर्मबन्धाद् सनत्कुमारो वधुकामदेवाद् हयशीर्षा मां पतिदेवहेलनाद् देवर्षिवर्य पुरुषार्चनान्तराद् कूर्मो हरिर्मां निरयादशेषाद् धन्वन्तरिर्भगवान् पार्थ्वपत्याद् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोगादवताञ्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् अप्रबोधाद् बुद्धस्तु पाखण्डगणात् प्रमादाद्
कल्की कले कालमलात् प्रपातु धर्मावनायोरु कृदावतारः माम केशवो गदया प्रादरव्याद् गोविंद आसंगवमातवेणुः नारायण प्राग्न उदात शक्तिः मध्यम दिने विष्णुररीन्द्रपाणिः देवो पराग्ने मधुहो ग्रदन्वा सायं त्रिदामावधु माधवो माम दोषे ऋषिकेश उदार्त रात्रे निशीदये गोवधु पद्मनाभः श्रीवत्सदामा पररात्र ईशः प्रत्युष ईशोऽसिदरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमी ब्रह्मत्समन्ताद् भगवत् प्रयुक्तं दन्दग्धि दन्दग्ध्य रिसैन्यमाशु कक्षं यदावादसगोहुदाशः गदेश निस्पर्शन विस्फुलिंगे निष्पिंडि निष्पिंड्य जिद प्रियासी कूष्माण्डवैनायगयक्ष रक्षो भूदग्रहांश्चूर्णय चूर्णयारीन् त्वं यादुदान प्रमद प्रेदमातृ पिशाच विप्रग्रह घोरदृष्टीन् धरेन्द्र विद्रावय कृष्णपूरितः भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मदारा शिवरारि सैन्य मीश प्रयुक्तो मम चिन्दि चिन्दि चक्षुंषि चर्मं च दचन्द्र चादय द्विषामगोनां हर पाप चक्षुषां यन्नो भयं गृहेभ्यो भूत् केदुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्टृभ्यः भूतेभ्यो म्होभ्य एव वा सर्वाण्येदानि भगवन् नामरूपास्त्रकीर्तनाद् प्रयान्तु संक्षयं सद्यः येन श्रेयप्रदीपकाः गरुडो भगवान् स्तोत्र स्तोभच्छन्दोमय प्रभुः रक्षत्वशेषकृच्छ्रेभ्यः विश्वक्सेन स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनप्राणान् पान्तु पार्षदभूषणाः यदा हि भगवान्नेव वस्तुतः सदसच्चयद् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पादु सर्वैः स्वरूपैर्न सदा सर्वत्र सर्वगः विदिक्षु दिक्षुर्द्वमदः समन्दाद् अन्तर्बहिर्भगवान् नारसिंह प्रहापयालोगभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यादं वर्मनारायणात्मकं विजेश्यस्य जसायेन दंशिदो असुरयूधपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषां पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यः व्याघ्रादिभ्यश्च कर्हिचिद् इमां विद्यां पुरा कश्चिद् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनी तस्योपरि विमानेन गन्धर्वपदिरेकदा ययौ चित्ररथस्त्रीभिः मृदो यत्र द्विजक्षयः गगनान्यपदत् सद्यः सविमानो ह्य वाक्षिराः स बालखिल्य वचनाद् अस्तिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगाद् श्रीशुक उवाच यायिदं शृणुयात्काले योधारयति चादृदः
तम नमस्यन्ति भूतानि मुच्यते सर्वतो भयाद् एतां विद्यामधिगदः विश्वरूपाचदक्रदुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृदे असुरान् न भोग्यवस्तूनि न नागपृष्ठं न सिद्धिलाभं परमीशकाङ्क्षे प्रसन्नमन्दस्मितसुन्दरं ते मुगाम्बुजं दर्शय सन्ततं मे गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायणा अखिलगुरो भगवन्नमस्ते।